नमो नमः सद्गुरुभ्यो सद्गुरुभ्यो नमो नमः नमो नमः सद्गुरुभ्यो सद्गुरुभ्यो नमो नमः ज्ञानवैराग्यसम्पूर्णान् हरिभक्तिपरायणान् पूर्वाचार्यानहं वन्दे सम्प्रदायप्रवर्तकान् प्रह्लादनारदपराशरपुण्डरीक व्यासाम्बरीश शुकशौनकभीष्मदाल्भ्यान् रुक्माङ्गदार्जुनवसिष्ठविभीषणादीन् पुण्यानिमान् परमभागवतान् स्मरामि काषाय दण्डकरकादिविभूषिताङ्गा वैराग्यभाग्यजलधे करुणानिधे त्वम् संसारकूपपतितस्य समाकुलस्य बोधेन्द्रदेवा मम देहि करावलम्बम् हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे कलये सुन्दराकारं सदैकप्रियदर्शनम् अज्ञाननाशकं देवं सद्गुरुं मुरलीधरम् जन्माद्यस्य यतोऽन्वयादितरतश्चार्तेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिः तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखात् अमृतद्रवसंयुतं पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावम् अखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोन्दम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुम् उपयामि गुरुं मुनीनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। प्रथमस्कन्धः अथ प्रथमोऽध्यायः जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्तेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवम् अत्र वस्तु शिवदं
तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिः तत्क्षणात् निगमकल्पतरोर्गलितम् फलम् शुकमुखात् अमृतद्रवसंयुतम् पिबत भागवतम् रसमादयम् मुहुरहो रसिका भुवि भावुकाः। नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः सत्रम् स्वर्गाय लोकाय सहस्रसममासत। त एकदा तु मुनयः प्रातर्हुतहुताग्नयः सत्कृतम् सूतमासीनम् पप्रच्चुरिदमादरात्। ऋषयवूचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि यान्युत। यानि वेदविदाम् श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूत परावरविदो विदुः। वेत्तत्त्वम् सौम्य तत्सर्वम् तत्त्वतस्तदनुग्रहात् ब्रूयुस्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत। तत्र तत्राञ्जसायुष्मन् भवता यद्विनिश्चितम् पुंसाम् एकान्ततः श्रेयः तन्न शंसितुमर्हसि। प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनाः मन्दाः सुमन्दमतयो मन्दभाग्या ह्युपद्रुताः। भूरीणि भूरि कर्माणि श्रोतव्यानि विभागशः अतः साधोऽत्र यत्सारम् समुद्धृत्य मनीषया ब्रूहि नः श्रद्ददानानाम् येनात्मा सम्प्रसीदति। सूत जानासि भद्रम् ते भगवान् सात्वताम् पतिः देवक्याम् वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणानाम् अर्हस्यङ्गानुवर्णितुम् यस्यावतारो भूतानाम् क्षेमाय च भवाय च। आपन्नः संसृतिम् घोराम् यन्नाम विवशो गृणन् ततः सद्यो विमुच्येत यद्भिबेति स्वयम् भयम्। यत्पादसंशयाः सूत मुनयः प्रशमायनाः सद्यः पुनन्ति उपस्पृष्टाः स्वर्धुन्यापोऽनुसेवया। को वा भगवतस्तस्य पुण्यश्लोकेऽड्यकर्मणः शुद्धिकामो न शृणुयात् यशः कलिमलापहम्। तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहि नः श्रद्ददानानाम् लीलया ददतः कलाः। अथाख्या हि हरेर्धीमन् अवतारकथाः शुभाः लीला विददत स्वैरम् ईश्वरस्यात्ममायया। वयम् तु न वितृप्याम उत्तमश्लोकविक्रमे यच्छृण्वताम् रसज्ञानाम् स्वादु स्वादु पदे पदे। कृतवान् किल वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढः कपटमानुषः। कलिम् आगतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घसत्रेण कथायाम् सक्षणा हरेः। त्वम् नः सन्दर्शितो धात्रा दुस्तरम् निस्तितीर्षताम् कलिम् सत्त्वहरम् पुंसाम् कर्णधारैवार्णवम्। ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वाम् काष्ठाम् अधुनोपेते धर्मः कं शरणम् गतः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे प्रथमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। अथ द्वितीयोऽध्यायः। व्यास उवाच इति सम्प्रश्नसंहृष्टो
विप्राणां रौमहर्षणिः प्रतिपूज्य वचस्तेषां प्रवक्तुमुपचक्रमे। सूत उवाच यं प्रव्रजन्तम् अनुपेतमपेतकृत्यम् द्वैपायनो विरहकातराजुहाव। पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावम् अखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मुनयः साधु पृष्टोऽहम् भवद्भिर्लोकमङ्गलम् यत्कृतः कृष्णसम्प्रश्नो येनात्मा सुप्रसीदति। स वै पुंसां परो धर्मो यतो भक्तिरधोक्षजे अहैतुक्यप्रतिहता ययात्मा सम्प्रसीदति। वासुदेवे भगवति भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यम् ज्ञानं च यदहैतुकम्। धर्मस्वनुष्ठितः पुंसाम् विश्वक्सेन कथासु यः नोत्पादयेत् यदि रतिम् श्रम एव हि केवलम्। धर्मस्य ह्यापवर्गस्य नार्तोऽर्तायोपकल्पते नार्तस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः। कामस्य नेन्द्रियप्रीतिः लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्तो यश्चेह कर्मभिः। वदन्ति तत्तत्त्वविदः तत्त्वं यज्ञानमद्वयम् ब्रह्मेति परमात्मेति भगवानिति शब्दते। तच्छ्रद्धधाना मुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतगृहीतया। अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागशः स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम्। तस्मादेकेन मनसा भगवान् सात्वतां पतिः श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा। यदनुध्यासिना युक्ताः कर्मग्रन्थिनिबन्धनम् चिन्तन्ति कोविदास्तस्य को न कुर्यात् कथारतिम्। शुश्रूषो श्रद्दधानस्य वासुदेव कथारुचिः स्यान्महत्सेवया विप्राः पुण्यतीर्थनिषेवणात्। शृण्वतां स्वकथां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्तो ह्यभद्राणि विधुनोति सुहृत्सताम्। नष्टप्रायेषु अभद्रेषु नित्यं भागवतसेवया भगवत्युत्तमश्लोके भक्तिर्भवति नैष्टिकी। तदा रजस्तमो भावाः कामलोभादयश्च ये चेतयेतैरनाविद्धम् स्थितं सत्त्वे प्रसीदति। एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानम् मुक्तसङ्गस्य जायते। विद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे। अतो वै कवयो नित्यम् भक्तिम् परमया मुदा वासुदेवे भगवती कुर्वन्ति आत्मप्रसादनीम्। सत्त्वं रजस्तम इति प्रकृतेर्गुणास्तैः युक्तः परः पुरुष एक इहास्य धत्ते। स्थित्यादये हरिविरिञ्चि हरेति संज्ञाः श्रेयांसि तत्र खलु सत्त्वतनोर्नृणां स्युः। पार्थिवाद् दारुणो धूमः तस्माद् अग्निस्त्रयीमयः
तमसस्तु रजस्तस्मात् सत्त्वं यद्ब्रह्मदर्शनम् भेजिरे मुनयोथाग्रे भगवन्तम् अधोक्षजम् सत्त्वं विशुद्धं क्षेमाय कल्पन्ते येनुतानिह मुमुक्षवो घोररूपान् हित्वा भूतपतीनत नारायणकलाः शान्ताः भजन्ति ह्यनसूयवः रजस्तमः प्रकृतयः समशीला भजन्ति वै पितृभूतप्रजेशादीन् श्रियैश्वर्यप्रजेप्सवः वासुदेवपरा वेदा वासुदेवपरामखाः वासुदेवपरा योगा वासुदेवपरा क्रियाः वासुदेवपरं ज्ञानं वासुदेवपरं तपः वासुदेवपरो धर्मो वासुदेवपरा गतिः स एवेदं ससर्जाग्रे भगवानात्ममायया सदसद्रूपया चासौ गुणमय्या गुणो विभुः तया विलसितेष्वेषु गुणेषु गुणवानिव अन्तः प्रविष्टा भाति विज्ञानेन विजृम्भितः यथा ह्यवहितो वह्निः दारुष्वेकस्वयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावैः भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष सत्त्वेन लोकान् वै लोकभावनः लीलावतारानुरतो देवतिर्यङ्नरादिषु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे द्वितीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। अथ तृतीयोऽध्यायः। सूत उवाच जगृहे पौरुषं रूपं भगवान् महदादिभिः सम्भूतं षोडशकलम् आदौ लोकसृक्षया यस्याम्भसि शयानस्य योगनिद्रां वितन्वतः नाभिह्रदाम्बुजादासीत् ब्रह्मा विश्वसृजां पतिः यस्यावयवसंस्थानैः कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वमूर्जितम् पश्यन्त्यदो रूपम् अधभ्रचक्षुषा सहस्रपादोरुभुजाननाद्भुतम् सहस्रमूर्धश्रवणाक्षिनासिकम् सहस्रमौल्यम्बरकुण्डलोल्लसत् एतन्नानावताराणाम् निधानम् बीजमव्ययम् यस्यांशांशेन सृज्यन्ते देवतिर्यङ्नरादयः स एव प्रथमम् देवः कौमारम् सर्गमास्थितः चचार दुश्चरम् ब्रह्मा ब्रह्मचर्यम् अखण्डितम् द्वितीयम् तु भवायास्य रसातलगताम् महीम् उद्धरिष्यन्नुपादत्त यज्ञेशः सौकरम् वपुः तृतीयम् ऋषिसर्गम् च देवर्षित्वम् उपेत्य सः तन्त्रम् सात्वतमाचष्ट नैष्कर्म्यम् कर्मणाम् यतः तुर्ये धर्मकलासर्गे नरनारायणावृषि भूत्वात्मोपशमोपेतम् अकरोद्दुश्चरम् तपः पञ्चमहाकपिलो नाम सिद्धेशः कालविप्लुतम् प्रोवाचासुरये साङ्ख्यम् तत्त्वग्रामविनिर्णयम् षष्ठे अत्रेरपत्यत्वम् वृतः प्राप्तो नसूयया आन्वीक्षिकीमलर्काय प्रह्लादादिव्यऊचिवान् ततः सप्तम आकूत्याम् रुचेर्यज्ञोऽभ्यजायत स यामाद्यैः सुरगणैः अपात्स्वायम्भुवान्तरम् अष्टमे मेरुदेव्याम् तु नाभेर्जात उरुक्रमः दर्शयन् वर्त्मधीराणाम्
सर्वाश्रम नमस्कृतम् ऋषिभिर्याचितो भेजे नवमं पार्थिवं वपुः दुग्धे माम् ओषधीर्विप्राः तेनायं स उषत्तमः रूपं स जगृहे मात्स्यं चाक्षुषोधधि सम्प्लवे नाव्यारोप्य महीमय्याम् अपाद्वैवस्वतं मनुम् सुरासुराणाम् उदधिं मत्नतां मन्दराचलम् दध्रे कमठरूपेण पृष्ठ एकादशे विभुः धान्वन्तरं 12 त्रयोदशमेव च अपाययत् सुरान् अन्यान् मोहिन्या मोहयन् स्त्रिया 14 नारसिंहं बिभ्रद्दैत्येन्द्रमूर्जितम् ददार करजैर्वक्षसि एरकां कटकृद्यता 15 वामनकम् कृत्वागाद् अध्वरं बलेः पदत्रयं याचमानः प्रत्यादित्सुः त्रिविष्टपम् अवतारे 16 पश्यन् ब्रह्मद्रुहो नृपान् 37 कृत्वः कुपितो निःक्षत्राम् अकरोन्महीम् ततः 17 जातः सत्यवत्यां पराशरात् चक्रे वेदतरोः शाका दृष्ट्वा पुंसोऽल्पमेधसः नरदेवत्वमापन्नः सुरकार्यचिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्याण्यतः परम् 19 मे वृष्णिषु प्राप्य जन्मनि रामकृष्णाविति भुवो भगवान् अहरद्भरम् ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषाम् बुद्धो नाम्ना जनसुतः कीकटेषु भविष्यति अतासौ युगसन्ध्यायाम् दस्युप्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्केर्जगत्पतिः अवतारा हि असङ्ख्येया हरेः सत्त्वनिधेर्द्विजाः यथा विदासिनः कुल्याः सरसस्युः सहस्रशः ऋषयो मनवो देवा मनुपुत्रा महौजसः कलाः सर्वे हरेरेव सप्रजापतयस्तथा एते चांशकलाः पुंसः कृष्णस्तु भगवान् स्वयम् इन्द्रारिव्याकुलं लोकम् मृडयन्ति युगे युगे जन्मगुह्यं भगवतो य एतत्प्रयतो नरः सायं प्रातर्गृणन् भक्त्या दुःखग्रामाद् विमुच्यते एतद्रूपं भगवतो ह्यरूपस्य चिदात्मनः मायागुणैः विरचितं महदाधिभिरात्मनि यथा नभसि मे गौघो रेणुर्वा पार्थिवोऽनिले एवं द्रष्टरि दृश्यत्वम् आरोपितम् अबुद्धिभिः अतः परं यदव्यक्तम् अव्यूढगुणव्यूहितम् अदृष्टाश्रुतवस्तुत्वात् स जीवो यत्पुनर्भवः यत्रे मे सदसद्रूपे प्रतिषिद्धे स्वसंविदा अविद्यया आत्मनि कृते इति तद्ब्रह्मदर्शनम् यद्येषो परता देवी माया वैशारदीमतिः सम्पन्न एवेति विदुः महिम्नि स्वे महीयते एवं जन्मानि कर्माणि ह्यकर्तुः अजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पतेः स वा इदं विश्वम् अमोघलीलः सृजत्यवत्यत्ति न सज्जतेऽस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः षाड्वर्गिकं जिघ्रति षड्गुणेशः न चास्य कश्चित् निपुणेन धातुः अवैति जन्तुः कुमनीशभूतिः नामानि रूपाणि मनोवचोभिः सन्तन्वतो नटचर्या विवाग्यः स वेदधातुः पदवीं परस्य दुरन्तवीर्यस्य रथाङ्कपाणेः यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम् अतेह धन्या भगवन्त इत्थम्
यद्वासुदेवे अखिललोकनाथे कुर्वन्ति सर्वात्मकम् आत्मभावम् न यत्र भूयः परिवर्त उग्रः इदम् भागवतम् नाम पुराणम् ब्रह्मसंहितम् इदम् भागवतम् नाम पुराणम् ब्रह्मसंहितम् उत्तमश्लोकचरितम् चकार भगवान् ऋषिः निःश्रेयसाय लोकस्य धन्यम् स्वस्त्ययनम् महत् तदिदम् ग्राहयामास सुतम् आत्मवताम् परम् सर्ववेदेतिहासानाम् सारम् समुद्धृतम् स तु संश्रावयामास महाराजम् परीक्षितम् प्रायोपविष्टम् गङ्गायाम् परीतम् परमर्षिभिः कृष्णे स्वधामोपगते धर्मज्ञानादिभिः सह कलौ नष्टदृशाम् एष पुराणार्कोऽधुनोदितः तत्र कीर्तयतो विप्राः विप्रर्षेर्भूरि तेजसः अहम् चाद्यगमम् तत्र निविष्टः तदनुग्रहात् सोऽहम् वः श्रावयिष्यामि यथाधीतम् यथामति। इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे तृतीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। अथ चतुर्थोऽध्यायः। व्यास उवाच इति ब्रुवाणम् संस्तूय मुनीनाम् दीर्घसत्रिणाम् वृद्धः कुलपतिः सूतम् बह्व्रचः शौनको ब्रवीत्। शौनक उवाच सूत सूत महाभाग वदनो वदताम् वर कथाम् भागवतीम् पुण्याम् यदाह भगवान् शुकः कस्मिन् युगे प्रवृत्तेयम् स्थाने वा केन हेतुना कुतः सञ्चोदितः कृष्णः कृतवान् संहिताम् मुनिः तस्य पुत्रो महायोगी समदृङ् निर्विकल्पकः एकान्तमतिरुन्निद्रो गूढो मूढैवेयते दृष्ट्वानुयान्तम् ऋषिम् आत्मजमप्यनग्नम् देव्यो ह्रिया परिददुः न सुतस्य चित्रम् तद्वीक्ष्य पृच्छति मुनौ जगदुस्तवास्ति स्त्रीपुंभिदा न तु सुतस्य विविक्तदृष्टेः कथम् आलक्षितः पौरैः सम्प्राप्तः कुरुजाङ्गलान् उन्मत्तमूकजडवत् विचरन् गजसाह्वये कथम् वा पाण्डवेयस्य राजर्षेर्मुनिना सह संवादः समभूत्तात यत्रैषा सात्वती श्रुतिः स गोदोहनमात्रम् हि गृहेषु गृहमेधिनाम् अवेक्षते महाभागः तीर्थीकुर्वंस्तदाश्रमम् अभिमन्युसुतम् सूत प्राहुर्भागवतोत्तमम् तस्य जन्म महाश्चर्यम् कर्माणि च गृणीहिनः स सम्राट् कस्य वा हेतोः पाण्डूनाम् मानवर्धनः प्रायोपविष्टो गङ्गायाम् अनादृत्याधिराट् श्रियम् नमन्ति यत्पादनिकेतमात्मनः शिवाय हानीय धनानि शत्रवः कथम् स वीरः श्रियमङ्गदुस्त्यजाम् युवैषतोत्स्रष्टुम् अहो सहासुभिः शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जनाः जीवन्ति नात्मार्थम् असौ पराश्रयम् मुमोच निर्विद्य कुतः कलेवरम् तत्सर्वम् न समाचक्ष्व पृष्टो यदिह किञ्चन मन्ये त्वाम् विषये वाचाम् स्नातम् अन्यत्र छान्दसात् सूत उवाच द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातः पराशराद्योगी वासव्याम् कलया हरेः स कदाचित् सरस्वत्याः
उपस्पृश्य जलं शुचि विविक्तदेश आसीन उदिते रविमण्डले परावरज्ञः स ऋषिः कालेनाव्यक्तरंहसा युगधर्मव्यतिकरम् प्राप्तं भुवि युगे युगे भौतिकानां च भावानां शक्तिह्रासं च तत्कृतम् अश्रद्धदानान् निस्सत्त्वान् दुर्मेधान् ह्रसितायुषः दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणां यत् दद्यौहितम् अमोघदृक् चातुर्होत्रं कर्म शुद्धं प्रजानां वीक्ष्य वैदिकम् व्यदधात् यज्ञसन्तत्यै वेदमेकं चतुर्विधम् ऋग्यजुस्सामाथर्वाख्या वेदाश्चत्वार उद्धृताः इतिहासपुराणं च पञ्चमो वेद उच्यते तत्र ऋग्वेदधरः पैलः सामगो जैमिनिः कविः वैशम्पायन एवैको निष्णातो यजुषामुत अथर्वाङ्गिरसाम् आसीत् सुमन्तुर्दारुणो मुनिः इतिहासपुराणानां पिता मे रोमहर्षणः तयेतर्षयो वेदं स्वं स्वं व्यस्यन् अनेकधा शिष्यैः प्रशिष्यैस्तच्छिष्यैः वेदास्ते शाखिनो भवन् त एव वेदा दुर्मेदैः धार्यन्ते पुरुषैर्यथा एवं चकार भगवान् व्यासः कृपणवत्सलः स्त्रीशूद्रद्विजबन्धूनां त्रयीनः श्रुतिगोचरा कर्मश्रेयसि मूढानां श्रेय एवं भवेदिह इति भारतमाख्यानं कृपया मुनिना कृतम् एवं प्रवृत्तस्य सदा भूतानां श्रेयसि द्विजाः सर्वात्मकेनापि यदा नातुष्यत् हृदयं ततः नातिप्रसीदद् हृदयः सरस्वत्यास्तटेषु जौ वितर्कयन् विविक्तस्त इदं प्रोवाच धर्मविद् धृतव्रतेन हि मया चन्दांसि गुरवोऽग्नयः मानिता निर्व्यलीकेन गृहीतं चानुशासनं भारतव्यपदेशेन ह्याम्नायर्थश्च दर्शितः दृश्यते यत्र धर्मादि स्त्रीशूद्रादिभिरप्युत तथापि बत मे दैह्यो ह्यात्मा चैवात्मना विभुः असम्पन्नैवा भाति ब्रह्मवर्चस्य सत्तमः किं वा भागवता धर्मा न प्रायेण निरूपिताः प्रियाः परमहंसानां त एव ह्यच्युतप्रियाः तस्यैवं खिलम् आत्मानं मन्यमानस्य खिद्यतः कृष्णस्य नारदोऽभ्यागात् आश्रमं प्रागुदाहृतम् तमभिज्ञाय सहसा प्रत्युत्थायागतं मुनिः पूजयामास विधिवत् नारदं सुरपूजितम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे चतुर्थोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। अथ पञ्चमोऽध्यायः। सूत उवाच अथ तं सुकमासीन उपासीनं बृहच्छ्रवाः देवर्षिः प्राह विप्रर्षिं वीणापाणिः स्मयन्निव। नारद उवाच पाराशर्य महाभाग भवतः कच्चिदात्मना परितुष्यति शारीर आत्मा मानस एव वा जिज्ञासितं सुसम्पन्नम् अपि ते महदद्भुतम् कृतवान् भारतं यस्त्वं सर्वार्थपरिबृंहितम् जिज्ञासितम् अधीतं च यत्तद्ब्रह्म सनातनम् अथापि शोचस्यात्मानम् अकृतार्थैव प्रभो। व्यास उवाच
अस्त्येव मे सर्वमिदं त्वयोक्तं तथापि नात्मा परितुष्यते मे तन्मूलम् अव्यक्तमगाधबोधम् पृच्छामहे त्वात्मभवात्मभूतम् स वै भवान् वेद समस्तगुह्यम् उपासितो यत्पुरुषः पुराणः परावरेशो मनसैव विश्वम् सृजत्यवत्यत्तिगुणैरसङ्गः त्वम् पर्यटन् अर्क इव त्रिलोकीम् अन्तश्चरो वायुरिवात्मसाक्षी परावरे ब्रह्मणि धर्मतो व्रतैः नातस्य मे न्यूनमलं विचक्ष्व श्रीनारद उवाच भवतानुदितप्रायम् यशो भगवतोऽमलम् येनैवासौ न तुष्येत मन्ये तद्दर्शनम् खिलम् यथा धर्मादयश्चार्ताः मुनिवर्यानुकीर्तिताः न तथा वासुदेवस्य महिमा ह्यनुवर्णितः न यद्वचः चित्रपदम् हरेर्यशो जगत्पवित्रम् प्रगृणीत कर्हिचित् तद्वायसम् तीर्थम् उशन्ति मानसा न यत्र हंसा निरमन्त्युशिक्षयाः तद्वाग्विसर्गो जनताघविप्लवो यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यम् अप्यच्युतभाववर्जितम् न शोभते ज्ञानमलम् निरञ्जनम् कुतः पुनः शश्वदभद्रमीश्वरे न चार्पितम् कर्म यदप्यकारणम् अथो महाभाग भवानमोघदृक् शुचिश्रवाः सत्यरतो धृतव्रतः उरुक्रमस्याखिलबन्धमुक्तये समाधिनानुस्मर तद्विचेष्टितम् ततोऽन्यथा किञ्चन यद्विवक्षतः पृथग्दृशस्तत्कृतरूपनामभिः न कुत्रचित् क्वापि च दुस्थिता मतिः लभेत वाताहत नौरिवास्पदम् जुगुप्सितम् धर्मकृतेऽनुशासतः स्वभावरक्तस्य महान् व्यतिक्रमः यद्वाक्यतो धर्म इतीतरस्थितो न मन्यते तस्य निवारणम् जनः विचक्षणो अस्यार्हति वेदितुम् विभोः अनन्तपारस्य निवृत्तितः सुखम् प्रवर्तमानस्य गुणैरनात्मनः ततो भवान् दर्शय चेष्टितम् विभोः त्यक्त्वा स्वधर्मम् चरणाम्बुजम् हरेः भजन् अपक्वोत पतेत्ततो यदि यत्र क्व वा भद्रम् अभूदमुष्य किम् को वात्ताप्तो अभजताम् स्वधर्मतः तस्यैव हेतोः प्रयतेत कोविदो न लभ्यते यद्भ्रमतामुपर्यदः तल्लभ्यते दुःखवदन्यतः सुखम् कालेन सर्वत्र गभीररंहसा न वै जनो जातु कथञ्चन व्रजेत् मुकुन्दसेव्यन्यवदङ्गसंसृतिम् स्मरन् मुकुन्दाङ्घ्रुपगूहनम् पुनः विहातुमिच्छेत् न रसग्रहो यतः इदम् हि विश्वम् भगवान् इवेतरो यतो जगत्स्थाननिरोधसम्भवाः तद्धि स्वयम् वेद भवांस्ततापि वै प्रादेशमात्रम् भवतः प्रदर्शितम् त्वमात्मनात्मानम् अवेह्यमोघदृक् परस्य पुंसः परमात्मनः कलाम् अजम् प्रजातम् जगतः शिवाय तत् महानुभावाभ्युदयो अधिगण्यताम् इदम् हि पुंसः तपसः श्रुतस्य वा स्विष्टस्य सूक्तस्य च बुद्धिदत्तयोः अविच्युतोऽर्थः कविभिर्निरूपितो यदुत्तमश्लोक गुणानुवर्णनम् अहम् पुरातीत भवे भवम् मुने तास्यास्तु कस्याश्चन वेदवादिनाम् निरूपितो बालक एव योगिनाम् शुश्रूषणे प्रावृषि निर्विविक्षताम्
ते मय्यपेताखिल चापलेर्भगे दान्ते अधृतक्रीडनकेऽनुवर्तिनी चक्रुः कृपाम् यद्यपि तुल्यदर्शनाः शुश्रूषमाणे मुनयोऽल्पभाषिणीम् उच्छिष्टलेपाननुमोदितो द्विजैः सकृत्स्म भुञ्जे तदपास्तकिल्बिषः एवम् प्रवृत्तस्य विशुद्धचेतसः तद्धर्म एवात्मरुचिः प्रजायते तत्रान्वहम् कृष्णकथाः प्रगायताम् अनुग्रहेण शृणवम् मनोहराः ता श्रद्धया मेनुपदम् विशृण्वतः प्रियश्रवस्यङ्गममाभवद्रुचिः तस्मिंस्तदा लब्धरुचेर्महामुने प्रियश्रवस्य स्खलिता मतिर्मम ययाहमेतत् सदसत्स्वमायया पश्ये मयि ब्रह्मणि कल्पितम् परे इत्थं शरत्प्रावृषिकावृतू हरेः विशृण्वतो मेनुसवम् यशोमलम् सङ्कीर्त्यमानम् मुनिभिर्महात्मभिः भक्तिः प्रवृत्ता आत्मरजस्तमोपः तस्यैवम् मेनुरक्तस्य प्रश्रितस्य हतैन सह श्रद्दधानस्य बालस्य दान्तस्यानुचरस्य च ज्ञानम् गुह्यतमम् यत्तत् साक्षाद्भगवतोदितम् अन्ववोचन् गमिष्यन्तः कृपया दीनवत्सलाः येनैवाहम् भगवतो वासुदेवस्य वेधसः मायानुभावमविदम् येन गच्छन्ति तत्पदम् एतत् संसूचितम् ब्रह्मन् तापत्रयचिकित्सितम् यदीश्वरे भगवति कर्म ब्रह्मणि भावितम् आमयो यश्च भूतानाम् जायते येन सुव्रता तदेव ह्यामयम् द्रव्यम् न पुनाति चिकित्सितम् एवम् नृणाम् क्रियायोगाः सर्वे संसृतिहेतवः त एवात्मविनाशाय कल्पन्ते कल्पिताः परे यदत्र क्रियते कर्म भगवत्परितोषणम् ज्ञानम् यत्तदधीनम् हि भक्तियोगसमन्वितम् कुर्वाणा यत्र कर्माणि भगवत्शिक्षया सकृत् गृह्णन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यम् वासुदेवाय धीमहि प्रद्युम्नाय अनिरुद्धाय नमः सङ्कर्षणाय च नमो भगवते तुभ्यम् वासुदेवाय धीमहि प्रद्युम्नायानिरुद्धाय नमः सङ्कर्षणाय च इति मूर्त्यभिधानेन मन्त्रमूर्तिम् अमूर्तिकम् यजते यज्ञपुरुषम् स सम्यग्दर्शनः पुमान् इमम् स्वनिगमम् ब्रह्मन् अवेत्यमदनुष्ठितम् अदान्मे ज्ञानमैश्वर्यम् स्वस्मिन् भावम् च केशवः त्वमप्यदभ्रश्रुतविश्रुतम् विभोः समाप्यते येन विदाम् बुभुत्सितम् आख्याहि दुःखैः मुहुरर्दितात्मनाम् सङ्क्लेशनिर्वाणम् उशन्ति नान्यथा इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे पञ्चमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। अथ षष्ठोऽध्यायः। सूत उवाच एवं निशम्य भगवान् देवर्षेर्जन्मकर्म च भूयः पप्रच्छतम् ब्रह्मन् व्यासः सत्यवतीसुतः। व्यास उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टभिस्तव वर्तमानो वयस्याद्ये ततः किमकरोत् भवान् स्वायम्भुवकया वृत्त्या वर्तितं ते परं वयः कथं चेदम् उदस्राक्षीः काले प्राप्ते कलेवरम् प्राक्कल्पविषयामेताम्
स्मृतिं ते सुरसत्तमा न ह्येष व्यवधात् काल एष सर्वनिराकृतिः नारद उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टृभिर्मम वर्तमानो वयस्याद्ये तत एतदकारशम् एकात्मजा मे जननी योषिन्मूढा च किङ्करी मय्यात्मजे अनन्यगतौ चक्रे स्नेहानुबन्धनम् सा स्वतन्त्रा न कल्पासीत् योगक्षेमम् ममेच्छति ईशस्य हि वशे लोको योषा दारुमयी यथा अहम् च तद्ब्रह्मकुले ऊशिवांस्तदपेक्षया दिग्देशकालाव्युत्पन्नो बालकः पञ्चहायनः एकदा निर्गताम् गेहात् दुहन्तीम् निशिगाम् पथि सर्पोदशत्पदा स्पृष्टः कृपणाम् कालचोदितः तदा तदहमीशस्य भक्तानाम् शम् अभीप्सतः अनुग्रहम् मन्यमानः प्रातिष्ठम् दिशमुत्तराम् स्फीताम् जनपदांस्तत्र पुरग्रामव्रजाकरान् खेटकर्वटवाटीश्च वनानि उपवनानि च चित्रधातुविचित्राद्रीन् इभ भग्नभुजद्रुमान् जलाशयान् शिवजलान् नलिनीः सुरसेविताः चित्रस्वनैः पत्ररतैः बिभ्रमद्भ्रमरश्रियः नलवेणुशरस्तम्भ कुशकी च गगह्वरम् एक एवातियातोऽहम् अद्राक्षम् विपिनम् महत् घोरम् प्रतिभयाकारम् व्यालोलूकशिवाजिरम् परिश्रान्तेन्द्रियात्माहम् त्रिट्परीतो बुभुक्षितः स्नात्वा पीत्वा ह्रदे नद्या उपस्पृष्टो गतश्रमः तस्मिन् निर्मनुजेरण्ये पिप्पलोपस्तास्थितः आत्मनात्मानमात्मस्थम् यथा श्रुतम् अचिन्तयम् ध्यायतश्चरणाम्भोजम् भावनिर्जितचेतसा औत्कण्ठ्याश्रुकलाक्षस्य हृद्यासीन्मे शनैर्हरिः प्रेमातिभरनिर्भिन्न पुलकाङ्गो अतिनिर्वृतः आनन्दसम्प्लवे लीनो नापश्यम् उभयम् मुने रूपम् भगवतो यत्तद् मनःकान्तम् शुचापहम् अपश्यन् सहसोत्तस्ते वैक्लव्यात् दुर्मना इव तिदृक्षुः तदहम् भूयः प्रणिधाय मनोहृदि वीक्षमाणोऽपि नापश्यम् अवितृप्तैवातुरः एवम् यतन्तम् विजने मामाहागोचरो गिराम् गम्भीरश्लक्ष्णया वाचा शुचः प्रशमयन्निव हन्तास्मिन् जन्मनि भवान् मामाम् द्रष्टुमिहार्हति अविपक्वकषायानाम् दुर्दर्शोऽहम् कुयोगिनाम् सकृद्यद्दर्शितम् रूपम् एतत्कामायते नघा मत्कामः शनकैः साधुः सर्वान् मुञ्चति हृक्षयान् सत्सेवया दीर्घया ते जाता मयि दृढामतिः हित्वा वद्यमिमम् लोकम् गन्तामज्जनतामसि मतिर्मयि निबद्धेयम् न विपद्येत कर्हिचित् प्रजासर्गनिरोधेऽपि स्मृतिश्च मदनुग्रहात् एतावदुक्त्वोपरराम तन्महत् भूतम् नभोलिङ्गमलिङ्गमीश्वरम् अहम् च तस्मै महताम् महीयसे शीर्ष्णावनामम् विदधेऽनुकम्पितः नामानि अनन्तस्य हतत्रपः पठन् गुह्यानि भद्राणि कृतानि च स्मरन् गाम् पर्यटन् स्तुष्टमनागतस्पृहः कालम् प्रतीक्षन् विमदो विमत्सरः एवम् कृष्णमतेर्ब्रह्मन् असक्तस्यामलात्मनः कालः प्रादुरभूत्काले तडित्सौदामनी यथा
प्रयुज्यमाने मयिताम् शुद्धाम् भागवतीम् तनुम् आरब्धकर्मनिर्वाणो न्यपतत् पाञ्चभौतिकः कल्पान्त इदमादाय शयानेऽम्भस्त्युदन्वतः शिशैषोः अनुप्राणम् विविशेऽन्तरहम् विभोः सहस्रयुगपर्यन्ते उत्थायेदम् सुसृक्षतः मरीचिमिश्रा ऋषयः प्राणेभ्योऽहम् च जग्निरे अन्तर्बहिश्च लोकाम् स्त्रीन् पर्येमि अस्कन्दितव्रतः अनुग्रहान् महाविष्णोः अविघातगतिः क्वचित् देवदत्तामिमाम् वीणाम् स्वरब्रह्म विभूषिताम् मूर्छयित्वा हरिकथाम् गायमानः चराम्यहम् प्रगायतु स्ववीर्याणि तीर्थपादः प्रियश्रवाः आहूत इव मे शीघ्रम् दर्शनम् याति चेतसि एतद्ध्यातुरचित्तानाम् मात्रा स्पर्शेच्छया मुहुः भवसिन्धुप्लवो दृष्टो हरिचर्यानुवर्णनम् यमादिभिर्योगपतैः कामलोभहतो मुहुः मुकुन्दसेवया यद्वत् तथात्माध्यानशाम्यति सर्वम् तदिदमाख्यातम् यत्पृष्टोऽहम् त्वया नघा जन्मकर्म रहस्यम् मे भवतश्चात्मतोषणम् सूत उवाच एवम् सम्भाष्य भगवान् नारदो वासवीसुतम् आमन्त्र्य वीणाम् व्रणयन् ययौ यादृच्छुको मुनिः अहो देवर्षिः धन्योऽयम् यत्कीर्तिम् शार्ङ्गधन्वनः गायन्माद्यन्निदम् तन्त्र्या रमयति आतुरम् जगत् इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे षष्ठोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः।